यदि ह्यहं न वर्तेयम् यदि ह्यहं न वर्तेयम् यदि ह्यहं न वर्तेयम् जातु कर्मण्यतन्द्रितः जातु कर्मण्यतन्द्रितः जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोका उत्सीदेयुरिमे लोका उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम् न कुर्यां कर्म चेदहम् न कुर्यां कर्म चेदहम् संकरस्य च कर्ता स्याम् संकरस्य च कर्ता स्याम् संकरस्य च कर्ता स्याम् उपहन्यामिमाः प्रजाः उपहन्यामिमाः प्रजाः उपहन्यामिमाः प्रजाः।